ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नवमोऽध्यायः। निशुम्भवधः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमाला पाशाङ्कुशौ च वरदा निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः चिच्छेदास्तांश्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरो निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्मचाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम् कोपाध्मातो निशुम्भोऽथ शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्छाप्यचूर्णयत् आविध्यातगदां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्वत्ममागता ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् सरतस्तस्ततात्युच्चैः गृहीतपरमायुधैः भुजैरष्टाभिरतुलैः व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषः चकारातीव दुस्सहम् पूरयामास ककुभो निजघण्टा स्वनेन च समस्तदैत्यसैन्यानां तेजो वधविधायिना ततः सिंहो महानादैः त्याजितेभमहामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः
अट्टाट्टहासमशिवम् शिवदूती चकारः तैः शब्दैरसुराश्रैसुः शुम्भः कोपम् परम् ययौ दुरात्मस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितम् देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिः मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनिस्वनो घोरो जितवानवनीपते शुम्भमुक्तान् शरान् देवी शुम्भस्तत्प्रहितान् शरान् चिच्छेदस्वशरैरुग्रैः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् स तदा विहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामातकार्मुकः आजघान शरैर्देवीं कालीं केसरिणम् तथा पुनश्च कृत्वा बाहूनाम् अयुतम् तनुजेश्वरः चक्रायुतेन दितिजश्चाधयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गात्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तुम् दैत्यसेना समावृतः तस्या पतत एवाशु गदाम् चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलम् समाददे शूलहस्तम् समायान्तम् निशुम्भममरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयानिसृतोपरः महाबलो महावीर्यः तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेदखड्गेन ततोऽसावपतद्भुवि ततः सिंहश्चखादोग्रम् दंष्ट्राक्षुण्णशिरोधरात् असुरांस्तांस्तथा काली शिवदूती तथा परात् कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नापेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डखण्डम् च चक्रेण वैष्णव्या दानवाकृताः वज्रेण चैन्द्रीहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः। ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। ॐ श्री जगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। दशमोऽध्यायः। शुम्भवधः। ध्यानम्। ॐ उत्तप्तहेमरुचिराम् रविचन्द्रवह्निनेत्राम् धनुषरयुताङ्कुशपाशशूलम् रम्यैर्भुजैश्च दधतीम् शिवशक्तिरूपाम् कामेश्वरीम् हृदि भजामि
धृतेन्दुलेखाम्। ॐ ऋषिरुवाच निशुम्भम् निहतम् दृष्ट्वा भ्रातरम् प्राणसम्मितम् हन्यमानम् बलम् चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावने पदुष्टे त्वम् मा दुर्गे गर्वमावह अन्यासाम् बलमाश्रित्य युध्यसे यातिमानिनी। देव्युवाच एकैवाहम् जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुः एकैवासीत् तदाम्बिका। देव्युवाच अहम् विभूत्या बहुभिः इह रूपैर्यदा स्थिता तत्संहृतम् मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रववृते युद्धम् देव्या शुम्भस्य चोभयोः पश्यताम् सर्वदेवानाम् असुराणाम् च दारुणम् शरवर्षैर्षितैर्शस्त्रैः तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्जतानि दैत्येन्द्रः तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयै उग्र हुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीम् आच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रः तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिता ततः खड्गमुपादाय शतचन्द्रम् च भानुमत् अभ्यधावत्तदा देवीम् दैत्यानामाधिपेश्वरः तस्या पतत एवाशु खड्गम् चिच्छेद चण्डिका धनुर्मुक्तैर्षितैर्बाणैः चर्मचार्ककरामलम् हताश्वः सत्तदा दैत्यः छिन्नधन्वा विसारथिः जग्राहमुद्गरम् घोरम् अम्बिका निधनोद्यतः चिच्छेदा पततस्तस्य मुद्गरम् निशितैर्शरैः तथापि सोऽभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् समुष्टिम् पातयामास हृदये दैत्यपुङ्गवः देव्यास्तम् चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैः देवीम् गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धम् खे तदा दैत्यः चण्डिका च परस्परम् चक्रतुः प्रथमम् सिद्ध मुनिविस्मयकारकम् ततो नियुद्धम् सुचिरम् कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीम् प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावात दुष्टात्मा चण्डिका निधनेच्छया तमायान्तम् ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पातयामास भित्त्वा शूलेन वक्षसि स गतासुः पपातोर्व्याम्
देवी शूलाग्रवीक्षतः चालयन् सकलाम् पृथ्वीम् साब्धिद्वीपाम् सपर्वताम् ततः प्रसन्नमखिलम् हते तस्मिन् दुरात्मने जगत्स्वास्थ्यमतीवाप निर्मलम् चाभवन्नभः उत्पात्य मेघासोल्काये प्रागासंस्ते शमम् ययुः सरितो मार्गवाहिन्यः तथा संस्तत्र पातिते ततो देवगणा सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितम् जगुः अवादयंस्तथैवान्ये न नृतुश्चाप्सरो गणाः वभुः पुण्यास्तथा वाताः सुप्रभो भूदिवाकरः जज्ज्वलुश्चाग्नयः शान्ताः शान्ता दिग्जनितस्वनाः ॐ जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भवधो नाम दशमोऽध्यायः। ॐ श्री जगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।